अथ 57 सर्गः। अकम्पनवधम् श्रुत्वा क्रुद्धो वैराक्षसेश्वरः किञ्चिद्दीनमुखश्चापि सचिवांस्तानुदैक्षत। स तु ध्यात्वा मुहूर्तम् तु मन्त्रिभिः संविचार्य च ततस्तु रावणः पूर्वदिवसे राक्षसाधिपः पुरीम् परिययौ लङ्काम् सर्वान् गुल्मानवेक्षितुम्। ताम् राक्षसगणैर्गुप्ताम् गुल्मैर्बहुभिरावृताम् ददर्शनगरीम् राजा पताकाध्वजमालिनीम्। रुद्धाम् तु नगरीम् दृष्ट्वा रावणो राक्षसेश्वरः उवाचात्महितम् काले प्रहस्तम् युद्धकोविदम् पुरस्योपनिविष्टस्य सहसा पीडितस्य नान्ययुद्धात् प्रपश्यामि मोक्षम् युद्धविशारदा। अहम् वा कुम्भकर्णो वा त्वम् वा सेनापतिर्मम इन्द्रजिद्वा निकुम्भो वा वहेयुर्भारमीदृशम् स त्वम् बलमतः शीघ्रमादाय परिगृह्य च विजयायाभिनिर्याहि यत्र सर्वे वनौकसः निर्याणादेव तूर्णम् च चलिता हरिवाहिनी नर्दताम् राक्षसेन्द्राणाम् श्रुत्वा नादम् द्रविष्यति चपला ह्यविनीताश्च चलचित्ताश्च वानराः न सहिष्यन्ति तेनादम् सिंहनादमिव द्विपाः विद्रुते च बले तस्मिन् रामः सौमित्रिणा सह अवशस्ते निरालम्बः प्रहस्तवशमेष्यति आपत्संशयिता श्रेयो नात्र निःसंशयीकृता प्रतिलोमानुलोमम् वा यत्तु नो मन्यसे हितम् रावणेनैव मुक्तस्तु प्रहस्तो वाहिनीपतिः राक्षसेन्द्रमुवाचेदमसुरेन्द्रमिवोषणा राजन्मन्त्रितपूर्वम् नः कुशलैः सह मन्त्रिभिः विवादश्चापि नो वृत्तः समवेक्ष्य परस्परम् प्रदानेन तु सीताया श्रेयो व्यवसितम् मया अप्रदाने पुनर्युद्धम् दृष्टमेव तथैव नः सोऽहम् दानैश्च मानैश्च सततम् पूजितस्त्वया सान्त्वैश्च विविधैः काले किम् न कुर्याम् हितम् तव न हि मे जीवितम् रक्ष्यम् पुत्रदारधनानि च त्वम् पश्य माम् जुहूषन्तम् त्वदर्थे जीवितम् युधि एवमुक्त्वा तु भर्तारम् रावणम् वाहिनीपतिः उवाचेदम् बलाध्यक्षान् प्रहस्तः पुरतः स्थितान् समानयत मे शीघ्रम् राक्षसानाम् महाबलम् मद्बाणानाम् तु वेगेन हतानाम् चरणाजिरे अद्य तृप्यन्तु माम् सादाः पक्षिणः काननौकसा। तस्य तद्वचनम् श्रुत्वा बलाध्यक्षा महाबलाः बलमुद्योजयामासुस्तस्मिन् राक्षसमन्दिरे सा बभूव मुहूर्तेन भीमैर्नानाविधायुधैः लङ्का राक्षसवीरैस्तैर्गजैरिव समाकुला हुताशनम् तर्पयताम् ब्राह्मणांश्च नमस्यताम् आज्यगन्धप्रतिवहः सुरभिर्मारुतो भवौ स्रजश्च विविधाकारा जगृहुस्त्वभिमन्त्रिताः सङ्ग्रामसज्जाः संहृष्टा धारयन् राक्षसास्तदा सधनुष्काः कवचिनो वेगादाप्लुत्य राक्षसाः रावणम् प्रेक्ष्य राजानम् प्रहस्तम् पर्यवारयन् अथामन्त्र्यतु राजानम् भेरीमाहर्त्य भैरवाम् आरुरोहरथम् युक्तः प्रहस्तः सज्जकल्पितम् हयैर्महाजवैर्युक्तम् सम्यक् सूतम् सुसंयतम् महाजलदनिर्घोषम् साक्षाच्चन्द्रार्कभास्वरम् उरगध्वजदुर्धर्षम् सुवरूथम् स्वपस्करम् सुवर्णजालसंयुक्तम् प्रहसन्तमिव श्रिया ततस्तम् रथमास्थाय रावणार्पितशासनः लङ्काया निर्ययौ तूर्णम् बलेन महतावृतः ततो दुन्दुभिनिर्घोषः पर्जन्यनिनदोपमः वादित्राणाम् च निनदः पूरयन्निव मेदिनीम् शुश्रुवे शङ्खशब्दश्च प्रयाते वाहिनीपतौ निनदन्तः स्वरान् घोरान् राक्षसा जग्मुरग्रतः भीमरूपा महाकायाः प्रहस्तस्य पुरःसराः नरान्तकः कुम्भहनुर्महानादः समुन्नतः
प्रहस्तसचिवाह्येते निर्ययुः परिवार्यतम् व्यूढेनैव सुघोरेण पूर्वद्वारात् स निर्ययौ गजयूथनिकाशेन बलेन महता वृतः सागरप्रतिमौघेन वृतस्तेन बलेन सह प्रहस्तो निर्ययौ क्रुद्धः कालान्तकयमोपमः तस्य निर्याणघोषेण राक्षसानाम् च नर्दताम् लङ्कायाम् सर्वभूतानि विनेदुर्विकृतैश्वरैः व्यभ्रमाकाशमाविश्य मांसशोणितभोजनाः मण्डलान्यपसव्यानि खगाश्चक्रूरथम् प्रति वमन्त्यः पावकज्वालाः शिवा घोराववाशिरे अन्तरिक्षात्पपातोल्का वायुश्च परुषम् बभौ अन्योन्यमभिसंरब्धा ग्रहाश्च न चकाशिरे मेघाश्च खरनिर्घोषा रथस्योपरि रक्षसः बवर्षोरुधिरम् चास्य शिशिचुश्च पुरःसरान् केतुमूर्धनि गृध्रस्तु विलीनो दक्षिणामुखः नदन्नुभयतः पार्श्वम् समग्राम् श्रियमाहरत् सारथेर्बहुशश्चास्य सङ्ग्राममवगाहतः प्रतोदोऽन्यपतद्धस्तात् सूतस्य हयसादिनः निर्याणश्रीश्च याच स्याद्भास्वरा च सुदुर्लभा साननाशमुहूर्तेन समे च स्खलिता हयाः प्रहस्तन्तम् हि निर्यान्तम् प्रख्यातगुणपौरुषम् युधिनाना प्रहरणा कपिसेनाभ्यवर्तत अथ घोषः सुतुमुलो हरीणाम् समजायत वृक्षानारुजताम् चैव गुर्वीर्वैगृह्णताम् शिलाः नदताम् राक्षसानाम् च वानराणाम् च गर्जताम् उभे प्रमुदिते सैन्ये रक्षो गणवनौकसा वेगितानाम् समर्थानामन्योन्यवधकाङ्क्षिणाम् परस्परम् चाह्वयताम् निनादः श्रूयते महान् ततः प्रहस्तः कपिराजवाहिनीमभिप्रतस्थे विजयाय दुर्मतिः विवृद्धवेगाम् च विवेशताम् च मूम् यथा मुमूर्षुः शलभो विभावसुम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 57 सर्गः।